सप्तविंशदशकः सताक्षि अवतारः। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते। दैत्यः पुरा कश्चन दुर्गमाख्यः प्रसादितात् पद्मभवात् तपोभिः अवैदिकं वैदिकमप्यगृह्णान् मन्त्रं समस्तं दिविषज्जयैषी। वेदे गृहीते दितिजेन विप्राः श्रुतिस्थिरा विस्मृतवेदमन्त्राः सान्ध्यानि कर्माण्यपि नैव चक्रुः क्षितिस्त्ववेदाध्ययना बभूव। हृतेषु मन्त्रेष्वखिलेषु पूजा यज्ञादिभूमौ न कृतं मनुष्यैः सुरा अशक्तास्तदलाभखिन्ना दैत्येन युद्धे बलिना जिताश्च। त्यक्त्वा दिवं ते गिरिगह्वरेषु निलीय वर्षाणि बहूनि निन्युः। वृष्टेरभावाद्धरणी च शुष्क जलाशयातर्षनिपीडिताभूत्। सर्वे तृषार्ताश्च हिमाद्रिमेत्य त्वां ध्यानपूज्यानुतिभिर्भजन्तः प्रसादयामासुरणेककोटि ब्रह्माण्डकर्त्रीमखिलार्तिहन्त्रीम्। दृष्टा दयार्द्राक्षिशता त्वमेभिः कृपाश्रुवर्षैर्नवरात्रमुर्व्याम् जलाशयान् पूर्णजलांश्चकर्थ जनाशताक्षीत्यभिधां ददुस्ते। क्षुत्पीडितानां च चराचराणां सर्वत्र नानाविधमन्नमिष्टम् स्वादूनि मूलानि फलानि चादाः शाकम्भरीति प्रतिता ततो भूः। दैत्यस्तु विज्ञाय समस्तमस्त्र शस्त्रैः ससैन्यः प्रहरन् वपुस्ते रणाङ्गणे सायकविद्धगात्रः सशब्दमुर्व्यां तरुवत्पपात। स चासुरात्मा खलु वेदमन्त्रान् चिरं पठन् स्वामभिवीक्षमाणः गतायुराविश्य परात्मनि त्वयि अवाप मुक्तिं मिषतां सुराणाम्। वेदान् हृदानब्ज भवानने त्वं पुनश्च निक्षिप्य जगत्सुरक्षाम् कृत्वानुता देवगणैर्नरैश्च तुष्टातिरो भो करुणार्द्रनेत्रा। भक्तस्य वै दुर्गतिनाशिनी त्वं सुखप्रदा दुर्गमहन्त्रि मातः दुर्गेति नाम्ना विदिता च लोके विचित्ररूपास्तव देवि लीलाः। कोऽप्यस्ति चित्ते मम दुर्गमोऽयं ज्ञातस्त्वया नैव मया तु देवी यः सन्ततं दृह्यति मे तमाशु संहृत्य मां रक्ष नमो नमस्ते। मङ्गलरूपिणि मदियिनि शूलिनि मन्मदपाणियळे சங்கடம் நீக்கிட சடுதியில் வந்திடும் சங்கரி சௌந்தரியே. கங்கண பாணியன் கணிமுகம் கண்டனல் கற்பக காமினியே. ஜய ஜய சங்கரி கௌரி கிருபாகரி துக்க நிவாரணி காமாட்சி. ॐ श्रीमात्रे नमः।